चतुर्दशम् सम्भाषणम् वार्षिकोत्सवः अम्ब महती बुभुक्षा अस्ति सुधे किमर्थम् त्वरा मम विद्यालये वार्षिकोत्सवः अस्ति तत्र नाटकम् गीतम् नृत्यम् भाषणम् कार्यक्रमाः सन्ति षिकोत्सवे किम् करोति वृन्दगाने अहम् अस्मि मम सखी नृत्ये अस्ति बालकाः केवलम् नाटके सन्ति वयम् बालिकाः पुनः यष्टिक्रीडायाम् अपि स्मः द्वौ बालकौ विनोदनाटके स्तः

आवाम द्वे अपि वृन्दगाने यष्टिक्रीडायाम् च स्वः कुर्वन्ति मिलित्वा अद्य पुत्र्याः विद्यालये वार्षिकोत्सवः अस्ति वयम् शीघ्रम् गत्वा पुरतः उपविशामः